आदित्यहृदयसोऽस्त्रं ध्यानं जयति जयति सूर्यं सप्तलोकैकदीपं किरणसमितपापक्लेशदुःखस्य नाशम् अरुणकिरणकमलम् आदिम् आदित्यमूर्तिं सकलभुवनवन्द्यं भास्करं तं नमामि। स्तोत्रारम्भम्। तदोयुक्ततरिसाम्बं समरे चिन्तया स्थितं रावणं साकृतो दृष्ट्वा युद्धाय समुपस्थितं दैवदैश्य समागम्य दुष्टुमप्यकदोरणम् उपागम्य प्रवीतरामम् अगस्त्यो भगवान् ऋषिः राम राम महाबाहो शृणु गुह्यं सनातनम् येन सर्वा नरीन् वत्स समरे विजयिष्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावकं जपे नित्यम् अक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्तमानमुत्तमं रश्मिमन्त्रं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको शेषः तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पादिजभस्तिभिः एष ब्रह्मास्य विष्णुस्य शिरस्कन्धः प्रजापतिः महेन्द्रो धनदः कालो यमस्योमसभापतिः पितरो वसवस्य च अश्विनौ मरुदो मनुः वायुर्वन्यः प्रजाप्राणः ऋतुकर्ता प्रभाकरः आदित्यसविता सूर्यः गदः पूषाकपश्चिमा सुवर्णशत्रुशो भानुर्हिरण्यरेखा दिवाकरः हरिदश्वः सहस्राक्षिः सप्तसप्तिर्मरीचिमा तिमिरोन्मदनः सम्बुद्धस्था मार्ताण्डं शुमा हिरण्यगर्भशेखरः भास्करो रविः अग्निगर्भो देवः पुष्पः शङ्खनाशनः शिशिरनाशनः व्योमनादस्तमो देवी ऋष्यजुस्सामपारकः जनवृष्टिरवामित्वविंशतिः प्लवङ्गम् आदरी मण्डली मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजः यत्र सर्वो भवोद्भवः नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन् नमोऽस्तुते नमः पूर्वाय त्रये पश्चिमाय त्रये नमः योगिर्गणानां पतये दिनाधिपतये नमः जयाय जयभद्राय हर्येश्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नमो उग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः ब्रह्मेशानाशिदेशाय सूर्यादादित्यवत्ससे वासुदे सर्वभक्षाय रौद्राय रवसे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नाय स्मितात्मने कृतघ्नाय देवाय ज्योतिसम्पदये नमः तप्तसामि करापाय वस्मये विश्वकर्मणे नमस्तमो विनिघ्नाय ऋषये लोकसाक्षिणे नायत्येष सर्वैर्भूतं तदेव सृजति प्रभुः स्वायत्येष सबत्येष वर्षत्येष तपस्विभिः एष शुद्धेषु जागर्तिभूतेषु परिनिष्ठितः एष एवाग्निहोत्रं च फलं चैवाग्निहोत्रिणा वेदाश्चक्रकृतश्चैव क्रतूनो फलमेव च यानि कृत्यानि लोकेषु सर्व एष रविः प्रभुः येन मापत्सु कृच्छेषु कान्धरेषु तयेषु च कीर्तयन् पुरुषस्य नावशेषि राघव भूतेश्वरमेकाख्यो देवदेवं जगत्पति एतत्त्रिगुणितं जप्त्वा युक्तेषु विदिश्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं वदिष्यसि एवमुक्त्वा तदागस्त्यो जगाम सयदागतम् एतच्छ्रुत्वा महातेजाः तस्थशोको अभवत्तः तारयामास सुप्रीदहो राघवः प्रयत्त्ववेदात्मा आदित्यं प्रेक्ष्य जप्त्वासु परं हर्षं पवाप्तवान् क्रीडाशम्य शिशीर्भूत्वा धनुरागाय वीर्यमान् रावणं प्रेक्ष्य शिष्टात्मा युद्धाय समुपागमत् सर्वयत्नेन महता तस्य कृतोऽभवत् अदरविदरवदन् निरीक्ष्य रामं मुदितमनः परमं प्रकृष्यमाणः ऋषिकरपदि संशयं विदित्वा सुरगणमध्ये वशस्वरेति सूर्यं सुन्दरं लोकनाथम् अमृतं वेदान्तसारं शिवं ज्ञानब्रह्ममयं सुरेशम् अमलं लोकैकजी सिद्धस्वयम् इन्द्रादित्यनराधिपं सुरगुरुं त्रैलोक्यचूडामणि ब्रह्मविष्णुशिवस्वरूपहृदयं वन्दे सदा भास्करं भानो भास्कर भास्करं चन्द्ररत्न दिवाकर आयुरारोग्य ऐश्वर्यं पुत्रांशदेशिकम्
record for the insurance company.